एलालवङ्गघनसारसुगन्धितीर्थं दिव्यं वियत्सरितु हेमघटेषु पूर्णं धृत्वा जवैदिकशिखामणयः प्रहृष्ट तिष्ठन्ति वेङ्कटपते तव सुप्रभातं भाश्वानुदेति विकचानि सरोरुहाणि सम्पूरयन्ति निनधैककुभो विहङ्गा यन्ति तव हि मङ्गलवस्तु हस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातं ब्रह्मादया सुरवरः समहर्षयस्ते सन्तः सनन्दनमुखास्त्वदयोगिवर्याः माश्रयन्ति तव हि मङ्गलवस्तु हस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम् लक्ष्मीनिवासनिरवध्यगुणैक सिन्धो संसारसागरसमुत्थरणैकसेथो वेदान्तवेजनिज भोग्य, श्रीवेङ्कटाचलपते तव सुप्रभातम् इत्थं वृषाचलपतेरिह सुप्रभातम् एमानवा प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते